उद्या चन्दन कुङ्कुमारुणपयो ताराभिरां प्लावितां नानानर्घमणिप्रवालघटितां दत्ताङ्ग्रहाणाम्बिके आम्रष्टां सुरसुन्दरीभिरभितो हस्ताम्बुजैर्भक्तितो माता सुन्दरि भक्तकल्पलतिके श्रीपादुका मादरात् देवेन्द्रादिविरचितं सुरगणै राधाय सिंहासनं चञ्चात् काञ्चन सञ्चयाभिरचितं चारुप्रभाभास्वरम् एताचम्पककेतकी परिमलं तैलं महानिर्मलं गन्धोत्वरतनमादरेण तरुणी दत्तं गृहाणाम्बिके पश्चाद्देवि गृहाण शम्भुगृहिणी श्रीसुन्दरी प्रायसो गन्धाद्रव्यसमूहनिर्भरतरं धात्रीफलं निर्मलम् तत्केशान् परिशोध्य कङ्कतिकया मन्दाकिनी स्रोतसी स्नात्वा प्रोज्ज्वल गन्धकं भवतु हे श्रीसुन्दरी त्वन्मुदे सुराधिपति कामिनी कर सरोज नाली धृता सचन्दन कुङ्कुमा गुरुभरेण बिभ्राजिताम् महापरिमलोज्ज्वलां सरसशुद्ध कस्तूरिकां ग्रहाण वरदायिनी त्रिपुरसुन्दरी श्रीप्रदे गन्धर्वामर किन्नर प्रियतमा सन्तानस्ताम्बुजा प्रस्तारैर्ध्रियमाणमुत्तमतरं काश्मीर जा पिञ्जरो मातर्भास्वर भानुमण्डल लसत् कान्तिप्रदानोज्ज्वलं चैतन्यनिर्मलमातनोतु भूषणं श्रीसुन्दरी त्वन्मुदं स्वर्णाकल्पितकुण्डले श्रुतियुगे हस्ताम्बुजे मुद्रिका मध्ये सारसनानितम्बफलके मञ्जीरमङ्घ्रिद्वये हारो वक्षसि कङ्कणौ गुणररत् कारौ कराद्वन्द्वके विन्यास्तं मुकुटं शिरस्य नुदिनं दत्तोन्मदस्तूयताम् ग्रीवायां धृतकान्तिकान्तिपटलं ग्रैवेयकं सुन्दरं सिन्दूरं विलसल्ललाटफलके सौन्दर्यमोद्राधरम् राजत्कज्जलमुज्ज्वलोत्पलदल श्रीमोचने लोचने तद्दिव्यौषधि निर्मितं रचयतु श्रीशाम्भवी श्रीप्रदे आमन्दतरमन्दरोन्मथितदुग्धसिन्धोद्भवम् निसाकरकरोपमं त्रिपुरसुन्दरी श्रीप्रदे ग्रहाणमुखमीक्षितुं मुकुरबिम्बमाविद्रुमैर्विनिर्मितमघक्षिदे रतिकराम्बुदस्थायिनम् कस्तूरी द्रवचन्दना गुरुसुधा धाराभिराप्लावितं चम्पकपाटलादिसुरभिर्द्रव्यैः सुगन्धीकृतं देवास्त्रीगणमस्तकस्थितमः रत्नादिकुम्भव्रजै रम्भा साम्भवि सम्भ्रमेण विमलं। तं ग्रहाणाम्बिके।